अभीष्ट सिद्धि मंत्र सुनते ही आपकी सभी रुकावटें तुरंत दूर होने लगेगी और ढेरों पैसा, अपार धन दौलत आपके पास आने लगेगा। अगर आपका जीवन अनेक बाधाओं के जाल से घिरा हुआ है, हर तरफ रुकावटें, आपकी सफलता पर शत्रु पीड़ा और दारिद्र्य दोष का असर पड़ा हुआ है, तो आज आपकी ये सभी बाधाएं स्वतः समाप्त होने वाली हैं भक्तों, क्योंकि आज साक्षात रुद्र अवतार हनुमान का एक अत्यंत प्रभावशाली अभीष्ट सिद्धि महामंत्र आपके लिए लेकर आया हूँ। यह मंत्र सीधे आपकी सर्व बाधा जालम यानी सभी रुकावटों के जाल और त्रिसंकटों को नष्ट करने का आग्रह करता है। प्रचुर वित्तम नित्य लाभांच आकर्षय आकर्षय यानी यह आपकी आभा को इतना प्रभावशाली बनाता है कि शत्रु पीड़ा आपसे कोसों दूर रहती है और आपके जीवन में कार्य सफलता की शक्ति का उदय होता है, जिससे आपके पास प्रचुर धन आने का मार्ग तुरंत खुल जाता है भक्तों। बस आप भगवान आंजनेय हनुमान का स्मरण करके इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुने। हनुमान जी आपके बाधा जाल को अभी से काट कर हटा देंगे। सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम हम हनुमते रुद्रावताराय मम सर्व बाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुर वित्तम नित्य लाभान च आकर्षय आकर्षय शत्रु पीड़ाम दारिद्र्य दोषान च उन्मूलय उन्मूलय कार्य सिद्धये संपत्तिम च मे सत्वरम ददातु यश कीर्तिम बलम च अविरतम वर्धयतु सर्वत्रि संकटम सर्वकलेशम च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ओम
हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु
प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा।
ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा।
ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं
हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हम
हनुमते रुद्रावताराय मम सर्वबाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं
हनुमते रुद्रावताराय मम सर्वबाधा जालम तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यशकीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा।
ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा।
ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं
हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यश कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा।
ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। ॐ अं हं हनुमते रुद्रावताराय मम सर्वबाधाजालं तत्क्षणं नाशयतु नाशयतु प्रचुरवित्तं नित्यलाभान् च आकर्षय आकर्षय शत्रुपीडां दारिद्र्यदोषान् च उन्मूलय उन्मूलय कार्यसिद्धये सम्पत्तिं च मे सत्वरं ददातु यस्कीर्तिं बलं च अविरतं वर्धयतु सर्वत्रिसङ्कटं सर्वकलेशं च अपहन्तु अपहन्तु रामदूताय तुभ्यं स्वाहा। अपने जीवन को यश, कीर्ति और अविरत बल से परिपूर्ण रखने के लिए आप अपना कर्म सही रखें और आज से शुरू करते हुए 108 दिन तक नित्य दिन एक बार इस मंत्र पाठ को पूरा सुने। मंत्र को लाइक शेयर करें और अगर आप इस दरबार में पहली बार पधारे हैं तो चैनल को सब्सक्राइब करके इस दरबार की घंटी को जरूर बजाएं। रुद्रावतार हनुमान पर आस्था रखें, आपका जीवन बाधा मुक्त रहेगा और आप हमेशा खुशहाल रहेंगे भक्तों।